श्री आञ्जनेय अष्टोत्तरशतनामस्तोत्रम् आञ्जनेयो महावीरो हनुमान्मारुतात्मजः तत्त्वज्ञानप्रदः सीता देवीमुद्राप्रदायकः अशोकवनिकाच्छेता सर्वमायाविभञ्जनः सर्वबन्धविमोक्ता च रक्षो विध्वंसकारकः परविद्यापरिहारः परशौर्यविनाशनः परमन्त्रनिराकर्ता परयन्त्रप्रभेदकः सर्वग्रहविनाशी च भीमसेन सहायकृत् सर्वदुःखहरः सर्वलोकचारी मनोजवः पारिजातद्रुमलस्थः सर्वमन्त्रस्वरूपवान् सर्वतन्त्रस्वरूपी च सर्वयन्त्रात्मकस्तथा कपीश्वरो महाकायः सर्वरोगहरः प्रभुवो बलसिद्धिकरस्सर्वविद्यासम्प्रदायकः कपिसेनानायकश्च भविष्यच्चतुरानः कुमारब्रह्मचारी च रत्नकुण्डलदीप्तिमान् सञ्चलद्वालसन्नद्धलम्बमाना शिखोज्ज्वलः महाबलपराक्रमः कारागृहविमोक्ता च शृङ्खलाबन्धमोचकः सागरोत्तारकः प्राज्ञो रामदूतः प्रतापवान् अञ्जनागर्भसम्भूतो बालार्कस्य दृशाननः विभीषणप्रियकरो दशग्रीवकुलान्तकः लक्ष्मणप्राणदाता च वज्रकायो महाद्युतिः चिरञ्जीवी रामभक्तो दैत्यकार्यविघातकः अक्षहन्ता काञ्चनाभः पञ्चभक्तो महातपः लङ्किणीभञ्जनश्रीमान् सिंहिकाप्राणभञ्जनः गन्धमाधनशैलस्थो लङ्कापुरविदाहकः सुग्रीवसचिवो धीरो शूरो दैत्यकुलान्तकः सुरार्चितो महातेजा रामचूडामणिप्रदः कामरूपी पिङ्गलाक्षो वार्धिमैनाकपूजितः का कबलीकृतमार्ताण्डमण्डलो विजितेन्द्रियः रामसुग्रीवसन्धातमहिरावणमर्दनः महास्फटिकाभो वागधीशो नवव्याकृतिपण्डितः चतुर्बाहुर्दीनबन्धुर्महात्मा भक्तवत्सलः सञ्जीवननगाहर्त शुचिर्वाग्मी दृढव्रतः कालनेमिप्रमथनो हरिमर्कटमर्कटः दान्तश्शान्तः प्रसन्नात्मा शतकण्ठमदापहृत् योगी रामकथालोलः सीतान्वेषणपण्डितः वज्रद्रो वज्रनखो रुद्रवीसुद्दव इंद्रजिप्रहृतामोघ ब्रह्मास्त्र पार्थध्वज ध्वजाग्र संवासी शरप्जरभेदक दशबुर्लोकपूज्यो जाीतिर्धन सीता सीराम पादसेवाधुरंधर इत्येवं श्रीहनुमतो नाम्नाम् अष्टोत्तरं शतं यः पठेच्छृणुया नित्यं सर्वान् कामान् इति श्रीमद् आञ्जनेय अष्टोत्तरशतनामस्तोत्रम्